ॐ श्री गणेशाय नमः। देवाऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर् बभूव तं वे शरणं गतास्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मश्चनसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं तसुरा भवाय निषोदितोऽयं हधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यच्चेन्द्रमुख्यान् किल लोकपालान् सहेलया चैव तिरश्चकार सवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मणेन रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं तय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागतास्मः शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं यो युष्मद्स्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास् त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग् दत्तस्य यत् फलं तत्फलं समवाप्नोति कीर्तनच्छावणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्
बभूव तं वे शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं तसुराभवाय निषोदितोऽयं हधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यच्चेन्द्रमुख्यान् किल लोकपालान् सहेलया चैव तिरश्चकार सवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं तय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागता स्मः शरणं शरण्यं व्यास उवाच ततः विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं यो युष्मद्स्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत् फलं तत्फलं समवाप्नोति कीर्तनच्छावणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः।
नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्तिरूपं तसुराभवाय निषोदितोऽयं हधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यच्चेन्द्रमुख्यान् किल लोकपालान् सहेलया चैव तिरश्चकार सवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं तय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागता स्मः शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं यो युष्मद्स्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग्दत्तस्य यत् फलं तत्फलं समवाप्नोति कीर्तनच्छावणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोने बभूव तं वे शरणं गता स्मः नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने
प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं तसुराभवाय निषोदितोऽयं हधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यच्चेन्द्रमुख्यान् किल लोकपालान् सहेलया चैव तिरश्चकार सवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं तय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागता स्मः शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं यो युष्मद्स्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत् फलं तत्फलं समवाप्नोति कीर्तनच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गतास्मः नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मश्चनसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं तसुराभवाय निषोदितोऽयं हधुना किल त्वया
दैत्यो हिरण्याक्ष इति प्रगल्भः यच्चेन्द्रमुख्यान् किल लोकपालान् सहेलया चैव तिरश्चकार सवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं तय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागता स्मः शरणं शरण्यं व्यास उवाच ततः विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं यो युष्मद्स्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग्दत्तस्य यत् फलं तत्फलं समवाप्नोति कीर्तनच्छावणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोने बभूवतं वे शरणं गता स्मः नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं तसुराभवाय निषोदितोऽयं हधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यच्चेन्द्रमुख्यान् किल लोकपालान्
सहेलया चैव तिरश्चकार सवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं तय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागता स्मः शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं यो युष्मद्स्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत् फलं तत्फलं समवाप्नोति कीर्तनच्छावणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति।